നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अस्मिन् वर्षे विद्यालयप्रवेशन उत्सवः वैविध्यरूपेण एव आचरितुं केरळसर्वकारस्य शिक्षाविभागः AI दृश्य आविष्करणद्वारा प्रवेशनोत्सवः आविष्करोति। इदं प्रथमतया विद्यालयप्रवेशनगानम् AI साङ्केतिकद्वारा आविष्करोति च। प्रशस्तकवेः रफीक अहमद महोदयस्य कविता शकलस्य हिशम अब्दुल वहात् संगीतं गानालापनं च निरवहत्। गानरङ्गस्य आदिमभागे मुख्यमंत्री श्री VD सतीशन् महोदयः, शिक्षामंत्री श्री N शम्सुद्दीन् महोदयश्च भागभाजौ भवेताम्। कर्णाटकराज्ये मुख्यमंत्रीपदे श्री DK शिवकुमार जून मासस्य तृतीये दिने सत्यशपथं करिष्यति। कर्णाटकलोकभवनमेव सत्यशपथवेदी। एतद् वृत्तान्तं च राज्यपालककार्यालयं प्रति निवेदयति स्म। जून मासस्य तृतीये दिने सायङ्काले सपादपञ्चहोराकाले एव सत्यशपथः श्री DK शिवकुमार महोदयेन साकं नवमन्त्रिणश्च सत्यशपथं करिष्यन्ति। भूतपूर्वमुख्यमन्त्रिणं श्री सिद्धरामय्य महोदयं मूलसमितिसङ्घस्य अध्यक्षस्थाने अवरोढुं निश्चिकाय च। अभिनन्दनानि। धन्यवादः।